sokrutakrutam shantam bhutam ca bhavyam ca sarvameva shamastunah svaha om yam ya parameshini vadnevi brahma samshita yayaiva sasruje ghoram payaiva shantirastunah svaha om yidam yat parameshinam manovam brahma samshitam yenaiva sasruje ghoram tenaiva shantirastunah svaha om imani ani panchendriyani manashashthani mehruji brahmana samshitani yaireva sasruje ghoram taireva shantirastunah svaha om shanno mitrasham varunasham vishnu sham prajapati shanna indra brahaspati shanno bhavatparyama svaha om shanno mitrasham varunasham vivasvam shamantakah उत्पादाः पार्थिवान्तरिक्षाः शन्नो दिविचराग्रहाः स्वाहा ॐ शन्नो भूमिर्वेप्यमानाः शमुल्का निर्हतञ्चयत् शङ्गावो लोहित क्षीराः शम्भूमिरवतीर्यतीः स्वाहा ॐ नक्षत्रमुग्राभ्यदं शमस्तु नः शन्नो विचाराः शमुसन्धकृत्याः शन्नो निखाता वल्गाः शमुल्का देशो वसर्गाः शमुनो भवन्तु स्वाहा ॐ शन्नो ग्रहाश्चान्द्रमसाः शमादित्यश्च रावणा शन्नो मृत्युर्धूमकेतुः शं रुद्रा सिग्मतेजसः स्वाहा ॐ शं रुद्राः शं वसवः शमादित्याः शमग्नयः शन्नो महर्षयो देवाः शं देवाः शं बृहस्पतिः स्वाहा ॐ ब्रह्म प्रजापतिर्धाता लोका वेदाः सप्तऋषयोऽग्नयः तैर्मयि कृतं सत्यैरमिन्द्रो मे शर्म यच्छतो ब्रह्मा मे शर्म यच्छतो विश्वे मे देवाः शर्म यच्छन्तो सर्वे मे देवाः शर्म यच्छन्तो स्वाहा ॐ यानि कानिचित् छान्द्राणि लोके सप्तऋषयो विदुः सर्वाणि शम्भवन्त मे शं मे अस्वभयं मे अस्तु स्वाहा ॐ पृथिवी शान्तिरन्तरिक्षं शान्तिजोः शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे मे देवाः शान्तिः सर्वे मे देवाः शान्तिः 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 शान्तिभिः ताभिः शान्तिभिः सर्वशान्तिभिः शमयामोऽहं यदि अघोरं यदि अक्रूरं यदि अपापं तत् शान्तं तत् शिवं सर्वमेव शमस्तु नः